सा परवीत्यागात् श्रयन् भवति जायमाना त्वं धीरासा कामाय नयन्ति स्वादेव ॐ मनसा देवयन्ता। वस्त्रम् उपवस्त्रं समर्पयामि। ॐ जगोपवीतं परमं पवित्रं प्रजापतिरां सहजां पुरस्तात् आयो समग्रां प्रतिमोञ्च शुभ्रां जगोपवीतां बलमस्तु तेज। यज्ञोपवीति आचमनं प्रत्याचमनं शुद्ध्याचमनं जलं समर्पयामि। ॐ कस्तु ॐ त्वां गन्धर्वा अग्निस्त्वाम् इन्द्रस्त्वां बृहस्पतिः।